भोजराजसार्वभौमविरचित चम्पूरामायणे बालकाण्डम्। लक्ष्मीं तनोतु नितराम् इतरानपेक्षम् अङ्घ्रिद्वयं निगमशाखिशिखाप्रवालम् हैरम्बम् अम्बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधारधुरन्धरं नः। उच्चैर्गतिर्जगति सिद्ध्यति धर्मतश्चेत् तस्य प्रमा च वचनैः कृतकेतरैश्चेत् तेषां प्रकाशनदशा च महीसुरैश्चेत् तानन्तरेण निपतेत् क्वनु मत्प्रणामः। गद्यानुबन्धरसमिश्रितपद्यसूक्तिः हृद्या हि वाद्यकलया कलितेव गीतिः तस्माद्दधातु कविमार्गजुषां सुखाय चम्पूप्रबन्धरचनां रसनामदीया। वाल्मीकिगीतरघुपुङ्गवकीर्तिलेशैः तृप्तिं करोमि कथमप्यधुना बुधानाम् गङ्गाजलैर्भुवि भगीरथयत्नलुब्धैः किं तर्पणं न विदधाति नरः पितॄणाम्। वाचं निशम्य भगवान् स तु नारदस्य प्राचेतसः प्रवचसां प्रथमः कवीनां माध्यन्दिनाय नियमाय महर्षिसेव्यां पुण्याम् अवापतमसां तमसां निहन्त्रीम्। तत्र कञ्चन क्रौञ्चमिथुनादेकं पञ्चशरविद्धमपि व्याधेन अनुविद्धं निध्यायतो बद्धानुकम्पस्य भगवतो वाल्मीकेर्वदनारविन्दात् छन्दोमयी काचिदेवं निस्ससार सरस्वती। मानिषाद प्रतिष्ठां त्वम् अगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधिः काममोहितम्। तदनु समयोचितकृत्यं निर्वर्त्य स्वाश्रमं प्रति गतवती भगवती वाल्मीकौ। वाणीविलासम् अपरत्र कृतोपलम्भम् अम्भोजभूः असहमान इवाविरासीत् आभाति यत्कृतिः अनेकविधप्रपञ्चौ व्यजेन्द्रजालविधिसाधकपिच्छिकेव। ततः परमहर्षेण महर्षिणा विधिवदभ्यर्चितः परमेष्ठी मध्यलोकेऽपि स्ववृत्तं प्रकाशयितुं किल भवन्तमेव उपतिष्ठमानया अनया भारत्या रामचरितं यथा श्रुतं व्याक्रियताम् इति व्याहृत्य अन्तरधात्। अथ सरसिजयोनेराज्ञया रामवृत्तं करबदरसमानं प्रेक्ष्य दृष्ट्या प्रतीच्या शुभमतनुतकाव्यं स्वादुरामायणाख्यं मधुमयभणितीनां मार्गदर्शी महर्षिः। एनं प्रबन्धं प्रयोक्तुं कः समर्थः इति चिन्ताम् उपगतवती सति भगवती वाल्मीकौ। उपागतौ मिलितपरस्परोपमौ बहुश्रुतौ श्रुतिमधुरस्वरान्वितौ विचक्षणौ विविधनरेन्द्रलक्षणौ कुशीलवौ कुशलवनामधारिणौ। एतौ मुनिः परिगृह्य स्वां कृतिम् अपाठयत्। तौ पुनः इतस्ततौ गायमानौ दृष्ट्वा रामः प्रहृष्टमनाः स्वभवनम् आनीय भ्रातृभिः परिवृतः निजचरितं गातुम् अन्वयुङ्क्त। छन्दोमयीनां निलयस्य वाचाम् अन्ते वसन्तौ मुनिपुङ्गवस्य एतौ कुमारौ रघुवीरवृत्तं यथाक्रमं गातुमुपाक्रमेताम्।
अस्ति प्रशस्ता जनलोचनानाम् आनन्दसन्दायिषु कोसलेषु आज्ञासमुत्सारितदानवानां राज्ञाम् अयोध्येति पुरीरघूणाम् तामावसद्दशरथः सुरवन्दितेन सङ्क्रन्दनेन विहितासनसंविभागः वृन्दारकारि विजये सुरलोकलब्ध मन्दारमाल्यमधुवासितवासभूमिः अथ अस्मिन् अनपत्यतया दूयमानमानसे पुत्रार्थं क्रतुम् अश्वमेधं विधातुं मन्त्रिभिः समं मन्त्रयमाणे दशरथे सुमन्त्रः प्रहृष्टमनाः महर्षेः अंगदेशसंगत अवग्रहनिग्रहशौण्डस्य बिभाण्डकसूनोः अवश्यं ऋष्यशृङ्गस्य प्रसादात् प्रभवो भविता कुमाराणाम् इति सनत्कुमार उदीरितं पुरा वृत्तम् अस्मै दशरथाय कथयामास। सोऽपि सुमन्त्रवचनात् शान्ताधिः शान्ताकुटुम्बिनं सम्बन्धिनं मुनिम् आनीय वसिष्ठादिष्टम् अश्वमेधाध्वरं सरयूरोधसि विधाय तत्र पुत्र्यामिष्टिं विधिवत् कर्तुम् आरभत। तदनु हविराहरणाय धरणौ कृतावतरणाः सर्वे गीर्वाणगणाः शतमखप्रमुखाः चतुर्मुखाय दशमुखप्रतापग्रीष्मोष्मसम्प्लोषणम् आवेद्य तेन सह शरणमिति शार्ङ्गधन्वानं मन्वानाः नानाविधप्रस्तुतस्तुतयः क्षीराम्बुराशिम् आसेदुः। सन्तापघ्नं सकलजगतां शार्ङ्गचापाभिरामम् लक्ष्मीविद्युल्लसितमतसी गुच्छसच्छायकायम् वैकुण्ठाख्यं मुनिजनमनश्चातकानां शरण्यं कारुण्यापं त्रिदशपरिषत्कालमेघं ददर्श। क्षीराम्भोधेर्जठरमभितो देहभासां प्ररोहैः कालोन्मीलत्कुवलयदलाद्वैतमापादयन्तम् आतन्वानं भुजगशयने कामपिक्षौमगौरे निद्रामुद्रां निखिलजगति रक्षणे जागरूकाम्। प्रह्लादस्य व्यसनममितं दैत्यवर्गस्य दम्भं स्तम्भं वक्षस्थलमपि रिपोः यौगपद्येन भेत्तुम् बद्धश्रद्धं पुरुषवपुषा मिश्रिते विश्वदृष्टे दंष्ट्रारोचिः विशदभुवने रंहसा सिंहवेषे। नारायणाय नलिनायतलोचनाय नामावशेषितमहाबलिवैभवाय नानाचराचरविधायकजन्मदेश नाभिपुटाय पुरुषाय नमः परस्मै। इति प्रणम्य उत्थितान् एतान् स्तुतिरवमुखरितहरिन्मुखान् हरिहयप्रमुखान् अखिलान् अमरान् अरुणारुणतामरसविलासचोरैः लोचनमरीचिसन्तानैः आनन्दयन् अरविन्दलोचनः स्फुटमभाषत। अपि कुशलम् अमर्त्याः स्वागतं साम्प्रतं वः शमितदनुजदम्भा किन्नु दम्भोलिकेलिः अपि धिषणमनीषा निर्मिता नीतिमार्गाः त्रिदशनगरयोगक्षेमकृत्यै क्षमन्ते। एवं भगवतः कुशलानुयोगपुरःसरीम् अमृतासारसरसां सरस्वतीम् आकर्ण्य सम्पूर्णमनोरथानां सुमनसां संसत् पुंसे परस्मै विज्ञापयामास। देव,
कथम् अकुशलम् आविर्भवेत् भवता कृतावलम्बानाम् अस्माकं किन्तु अस्ति प्रशस्तविभवैर्विबुधैरलङ्घ्या लङ्केति नाम रजनीचर राजधानी माणिक्यमन्दिरभुवां महसां प्ररोहैः तेजस्त्रयाय दिनदीपदशां दिशन्ति एनां पुराणनगरीं नगरीति सालां सालाभिरामभुजनिर्जितयक्षराजः हेलाभिभूतजगतां रजनीचराणां राजा चिरादवति रावणनामधेयः यद्बाहुराहुरसनायितशस्त्रधाराः दिक्पालकीर्तिमयचन्द्रमसं ग्रसन्ति यद्वैरिणां रणमुखे शरणप्रदायी नैवास्ति कश्चिदमुमन्तकमन्तरेण अम्भोजसम्भवममुं बहुभिस्तपोभिः आराधयन् वरमवाप परैर्दुरापम् तस्मादशेषभुवनं निजशासनस्य लक्षीकरोति रजनीचरचक्रवर्ती तेन वयं पराधीना इव भवामः तथा हि सोऽयं कदाचित् क्रीडाधराधरमारुह्य सावरोधवधूजनः चरणाभ्यां सञ्चरेत चेत् आगमिष्यत्यागः इति अनाविष्कृत आतपः भयेन भगवान् सहस्रभानुरपि सङ्कुचितभानुरेव तत्सानूनि नूनं संश्रयते एष मृगाङ्कोऽपि मृगयायास परिश्रान्तिविश्रान्ते ससम्भ्रमं न मज्जनपरिवृते मज्जनगृहाभिमुखे दशमुखे तत्रत्य विचित्रतरशातकुम्भस्तम्भाग्रप्रत्यग्रप्रत्युप्तस्फटिकशिलाशालभञ्जिकापुञ्ज करतलकलितनिजोपलमयकलशमुखात् अच्छाच्छाम् अविच्छिन्नधाराम् अम्बुधाराम् निजकराभिमर्शात् आपादयन् तस्य प्रसादपिशुनानां सुनासीरचिरकाङ्क्षितानां 20विधवीक्षणानां क्षणमात्रं पात्रं भवति तेन पुलस्त्यनन्दनेन सङ्क्रन्दननन्दनात् स्वमन्दिरोद्यानमानीतस्य मन्दारप्रमुखस्य वृन्दारकतरुवृन्दस्य बन्दीकृतसुरसुन्दरी नयनेन्दीवरद्वन्द्वाच्च करारविन्दकलितकनककलशाच्च मन्दोष्णं स्यन्दमानैः अम्बुभिः जम्बालितालवालस्य पचेलिमानमपि कुसुमानां पतनभयम् आशङ्कमानाः पवमानाः परिस्पन्दितुमपि प्रभवो न भवन्ति एतेऽपि पावकाः रूढिशङ्कावहां हुतवहाख्यां वहन्तः तद्गृहे गार्हपत्यपुरोगाः पौरोगवधुरं दधते स एषः मानुषात् अवमाननम् आगमिष्यति इति अमन्वानः तदितरैः अवध्यत्वं चतुराननवरात् लब्ध्वा समुद्धतः सम्प्रति सम्प्रहारसमाक्रान्तदिगन्तदन्तावलदन्तकुन्तव्रणकिणस्थपुटितवक्षस्थलः स्थलकमलिनीं वनवारण इव रावणः त्रिलोकीम् अभिभवन् भवदीयान् इति अस्मान् न जातु किञ्चिदपि जानाति इति इन्द्रनीलाचलोदञ्चन्द्रिकाधवलस्मितः वाचमूचे सुधाधारां मधुरां मधुसूदनः भवताम् अपराधविधायिनस्तस्य यातुधानस्य निधनम् अधुनैव विधातुं शक्यम् किन्तु सरसिजासन शासनमपि अमोघीकुर्वन् उर्वीतले पुत्रीयतः सुक्राममित्रस्य दशरथस्य मनोरथमपि पूरयितुम् आदृतमानुषवेषः सन् अहमेव तं हनिष्यामि इति व्याहृत्य अन्तरधात्
ततः सा परिषदनिमिषाणाम् उन्मिषितहर्षाः हृषीकेशादेशात् प्रशमितदुर्दशानि निर्दशाननानि 14 भुवनानि बुद्ध्वा दुग्धसागरान् निरगात्। ततः तान् अमरान् प्राहस्म पितामहः। भवन्तस्तावत् अवतरिष्यतः लक्ष्मीसहायस्य साहाय्यार्थम् अप्सरप्रभृतिषु युवतिषु वानराच्छभल्लगोपुच्छनीलमुखवेषभृतः प्रचितप्रभावाः प्रजाः प्रजनयेयुः इति। पुरैव किल मम दृम्भारम्भे सम्भूतवान् जाम्बवानिति ततस्ते गीर्वाणगणाः तथा कुर्वन्। अथ वैतानाद्वैश्वानरात् नरः प्राजापत्यः सहेमपात्रः कश्चिदुत्थाय पुत्रीयते दशरथाय पायसम् अमृतप्रायं प्रायच्छत्। कौसल्यायै प्रथममदिशत् भूपतिः पायसार्धं प्रादादर्धं प्रणयमधुरं केकयेन्द्रस्य पुत्र्यै। एते देव्यौ तरलमनसः पत्युरालोच्य भावं स्वार्धांशाभ्यां स्वयमकुरुतां पूर्णकामां सुमित्राम्। अवभृते वसिते सरयूतटात् अथ यथा यथमुच्चलिते जने दशरथः परिपूर्णमनोरथः पुरमगात् पुरुहूतपुरोपमम्। अपाटवात् केवलमङ्गकानां मनोज्ञकान्तेर्महिषीजनस्य शनैः शनैः प्रोज्झितभूषणानि चकाशिरे दौहृदलक्षणानि। मन्दमन्दमपयद्वलित्रया गाधता विषयनाभिगह्वरा कोसलेन्द्रदुहितुश्शनैरभूत् मध्ययष्टिरपि दृष्टिगोचरा। न्यग्रोधपत्रसमतां क्रमशः प्रयाताम् अङ्गीचकार पुनरप्युदरं कृशाङ्ग्याः जीवातवे दशमुखोरगपीडितानां गर्भच्छलेन वसता प्रथमेन पुंसा। मध्यं तनुत्वादविभाव्यमानम् आकाशमासीदसितायताक्ष्याः गर्भोदये विष्णुपदापदेशात् कार्श्यं विहायापि विहाय एव। उच्चस्थे गृहपञ्चके सुरगुरौ सेन्दौ नवम्यां तिथौ लग्ने कर्कटके पुनर्वसुयुते मेषङ्गते पूषणी। निर्दग्धुं निखिलाः पलाशसमिधो मेध्यादयोध्यारणेः आविर्भूतम् अभूतपूर्वम् अपरं यत्किञ्चिदेकं महः। अथ रामाभिधानेन कवेः सुरभयन् गिरः अलञ्चकार कारुण्यात् रघूणाम् अन्वयं हरिः। तमेवम् अन्वजायन्त त्रयस्त्रेताग्नितेजसः अग्रजस्यानुकुर्वन्तः तैस्तैर्लोकोत्तरैर्गुणैः। भरतस्तेषु कैकेय्यास्तनयो विनयोज्ज्वलः अन्यौ लक्ष्मणशत्रुघ्नौ सुमित्रायां कृतोदयौ। एते ववृधिरे वीराः ब्रह्मक्षेमाय दीक्षिताः लोकानन्दमुकुन्दस्य 4 इव बाहवः। अथ कदाचित् अपरिमेयमायाभयानकयुद्धसमुद्धतदैत्यबलावस्कन्दकान्दिशीकवृन्दारकानीकपरिवार्यमाणरथः पङ्क्तिरथः तपश्चर्यजातानाम् आश्चर्याणाम् आयतनं त्रिशङ्कुयाजिनं भगवन्तं पद्यप्रबन्धमिव दर्शितसर्गभेदं प्राकृतव्याकरणमिव प्रकटितवर्णव्यत्यासं बुधमिव सोमसुतं कुशिकसुतम् अद्राक्षीत्। तदनु
तथाविधि कृतसपर्येण मर्यादातीतमहिम्ना महितेन गाधेतरहृदयेन गाधिनन्दनेन सत्रपरित्राणार्थम् इत्थम् अभ्यर्थितोऽभूत्। राजन् भवतस्तनयेन विनयाभिरामेण रामेण शरासनमित्रेण सौमित्रिमात्रपरिजनेन क्रियमाणक्रतुरक्षः रक्षो दुरितम् उत्तीर्य कृतावभृतः भवितुम् अभिलषामि इति। एतदाकर्ण्य कर्णपरुषं महर्षिभाषितम् अतिमात्रपुत्रवात्सल्यात् कौसल्या जानीहि सशल्यान्तःकरणोऽभूत्। ततस्तस्मिन् बहुप्रकारैः अवार्यनिश्चये भगवति विश्वामित्रे दशरथः तपनकुलहितेन पुरोहितेन एवम् अभिहितोऽभूत्। पर्याप्तभाग्याय भवानमुष्मै कुर्यात् सपर्यां कुशिकात्मजाय निर्यातु धानां वसुधां विधातुं निर्यातु रामः सह लक्ष्मणेन। एवं वसिष्ठेन प्रतिष्ठापितधृतिः दशरथः सुतप्रदानेन कुशिकसुतमनोरथमेव पूरयामास। योगेन लभ्यो यः पुंसां संसारापेतचेतसां नियोगेन पितुः सोऽयं रामः कौशिकमन्वगात्। तत्र सत्रं परित्रातुं विश्वामित्रो महामुनिः सौमित्रिसहितं रामं नयन्नयमवोचत। बलेन तपसा लब्धे बलेत्यतिबलेति च विद्येते मयि काकुत्स्थ विद्येते वितरामि ते। ततः गृहीतविद्यस्य दाशरथेः प्रदेशमेकं प्रदर्श्य भगवान् इत्थम् अकथयत्। अस्मिन् पुरा पुरभिदः परमेश्वरस्य भालान्तरालनयनज्वलने मनोभूः सद्यः प्रपद्य शलभत्वममुञ्चदङ्गं तस्मादमुं जनपदं विदुरङ्गसंज्ञम्। तदनु मानससरः प्रसृतां सरयूम् अतिक्रम्य वृत्रवधप्रवृद्धवृद्धश्रवः पङ्कक्षालनलब्धमलयोः मलदकरुषयोः नाम्नोः जनपदयोः सीम्नि कृतपादयोः दाशरथ्योः पुनः एवम् अब्रवीत्। यक्षस्सुकेतुर्द्रुहिणप्रसादाल्लेभे सुतां कामपिताटकाख्यां सुन्दः किलैनां परिणीय तस्यां मारीचनीचं जनयां बभूव। एकदा सुन्दे निहते मारीचः कुम्भसम्भवम् अभिभूय तस्य शापात् अवाप कौणपतां ताटकापि अभूत् पुरुषादिनी। सेयम् अब्जासनसिद्धसिन्धुरसहस्रप्राणात्मजेन सह जनपदविपदं विदधाना व्यापादनीया त्वया इति। रामः तम् आकर्ण्य स्त्रीवधशङ्काम् अकरोत्। किञ्च वैरोचनीं मन्थरां वसुन्धरा अपराधधुरन्धरां पुरन्दरेण निहतां जनार्दनकृतमर्दनां च भार्गवजननीं प्रदर्श्य दाशरथेः अमन्दां सुन्दवधूवधविचिकित्साम् उत्सारयामास। आश्रुतश्रुतवृत्तेन तेन सुन्दप्रियावधः तमेव अन्ववदत्तस्य चापश्चिञ्जारवच्छलात्। तत्काले पिशिताशनाशपिशुना सन्ध्येव काचिन्मुनेः अध्वानं तरसारुरोधरुधिरक्षोदारुणा दारुणा। स्वाधीने हनने पुरीं विदधति मृत्योस्वकृत्यात्यय क्रीडत् किङ्कर संघ संकट महाशृङ्गाटकां ताटका। अथ दाशरथेः कर्णम् आविशत्ताटका गुणः
तथा धनुर्गुणस्तूर्णं प्राविशत्तज्जिघांसया ततो भाविनि संग्रामे बद्धश्रद्धस्य ताटका स्वप्राणान् रामबाणस्य वीरपाणम् अकल्पयत् मुनिर्भृशाश्वोपज्ञानी ताटकामाथिने ददौ अस्त्राणि जृम्भकादीनि जम्भशासनशासनात् तत्र कञ्चन विरिञ्चि लोकप्रत्यादेशं प्रदेशं प्रदर्शयन् अवोचत् प्रतिदिनमवदातैः ब्रह्मनिष्ठैः प्रशमितभवखेदैः सादरं सेव्यमाने बलिनियमनहेतोः वामनः काननेऽस्मिन् बलिनियमपरः सन् ब्रह्मचारी चचार अपहृतविबुधार्तेर्वामनस्याजमूर्तेः अखिलभुवनभिक्षोः आश्रमानोकहानां ततिर्यमतिनीला व्याप्तदिग्व्योमसीमा स्वयमपि परिमातुं लोकमभ्युद्यतेव इति विविधरसाभिः कौशिकव्याहृताभिः श्रुतिपथमधुराभिः पावनीभिः कथाभिः गलितगहनकृच्छ्रं गच्छतोर्दाशरथ्योः समकुचदिव सद्यः तादृशं मार्गदैर्घ्यम् ततः सिद्धाश्रमं प्रविश्य विश्वामित्रः सत्रम् आरभत तदनन्तरम् अन्तरिक्षान्तरारात् आपतन्तम् आनीकभयानकं तं पलाशगणम् अवलोक्य पलायमानाः करगलितसमित्कुशाः कुशिकनन्दन अन्तेवासिनः ससम्भ्रमम् अभिलषित आहवाय राघवाय न्यवेदयन् हृत्वाद्रे शिखराणि तानि परितक्षिप्त्वा हसित्वा क्रुधा कृत्वा हस्तविघट्टनं तत इतस्थित्वा नटित्वा मुहुः सिक्त्वा क्ष्माम् असृजास्रजान्त्रकृतया बद्ध्वा कचान् खेचरान् दग्ध्वाग्नेः सदृशादृशा निशिचरा रुन्धन्ति रन्ध्रं दिवः सङ्क्रान्तवर्णान्तरगाधिसूनोः सम्पर्कपुण्यादिव रामभद्रः क्षात्रक्रमात् पिप्पलदण्डयोग्यः पलाशदण्डादृतपाणिरासीत् मारीच नीचमतिराहवमारचय्य क्षिप्तक्षणेन रघुनायकसायकेन मध्ये पयोनिधिभयेन निमग्नमूर्तिः वेषं पुपोष जलमानुषनिर्विशेषम् सुबाहुराहवोन्मत्तः कृत्तः काकुत्स्थपत्रिणा मुनीनाम् अनभिप्रेतः प्रेतनाथातिथिः कृतः वंशस्पृशा हृदयहारिफलान्वितेन रामेरितेन सहसायकेन स्नेहार्दितेन निरगात् अनुरागिणीव प्राणावलिर्हृदयतः पिशिताशनानाम् अथ निशिचरमाथाद्वीतवैतानविघ्नः मुनिरवभृत कृत्यं विश्वहृद्यं समाप्य अमनुत जयलक्ष्म्या राममाजौ समेतं यजनजनितमूर्त्या योक्तुमव्याजलक्ष्म्या पुरा खलु कुशेशयासनजन्म कुशाभिधानः राजर्षिः कुशाम्बप्रमुखैः चतुर्भिः कौशाम्बी महोदय धर्मारण्य गिरिव्रजाख्यानां पुरीणां कर्तृभिः पुत्री बभूव कुशनाभस्तु घृताच्यां कन्याशतम् अजनयत् कन्यास्ताः सन्नद्धयौवनाः कामयमानः पवमानः प्रत्याख्यानात् प्रत्यापन्न मन्युः आसाम् अवयवेषु अनार्जवम् अतनुत
अथ विदितवृत्तान्तेन कुशनाभेन तेन क्षमामेव प्रतिक्रियां मन्यमानेन चूलिसूनवे सौमदेयाय राज्ञे ब्रह्मदत्ताय दत्तास्ताः प्रकृतिस्थाः बभूवुः। पुनरपि कुशनाभस्तु पुत्रीयन् पितुः प्रसादात् अगाधसत्त्वान् गादिसंज्ञान् अस्मत्तातपादान् उदपादयत्। इत्थं दाशरथिः कौशिकोत्पत्तिकथानिशमन निरायामयामिनी यामानुबन्धः बन्धूकस्तबकसुन्दरबन्धुरेण सन्ध्यारागेण प्राचीमुखेन शोणीकृतेन शोणाभिधानं दधानेन नदेन प्रवर्तितप्रत्यूषकृत्यः कृतनियमेन मुनिना सह गङ्गाम् उपतिष्ठमानेन पथा प्रातिष्ठत। आजानपावनक्षीरां वृषानन्दविधायिनीं श्रुतिप्रणयिनीं सोऽयम् आपगामिव। अथ भागीरथी कथां श्रोतुकामाय रामाय भगवान् इदम् अभाषत। पुरा मनोरमा नाम सुमेरोरभवत्सुता गृहमेधी तयैवासीत् चक्रवर्ती धराभृताम्। कन्याद्वयममुष्यासीत् एका मन्दाकिनी तयोः अन्या भगवती साक्षात् चन्द्रचूडकुटुम्बिनी। तां नदीं विबुधा लब्ध्वा नाकलोकम् अनीनयन् तपस्यन्तीं गिरिर्गौरीं देवाय महते ददौ। शिवयोर्युञ्जतोर्वीर्यं दृष्ट्वा धात्र्यां समर्पितं पावकः प्रतिजग्राह दैवतैरनुनाथितः। अनपत्यानथामर्त्यान् बहुभार्याञ्च मेदिनीम् अकरोत् अम्बिका क्रोधः पुत्रालाभसमुद्भवः। अथ सेनान्यमिच्छद्भिः उक्तः स ब्रह्मभिः सुरैः वह्निरह्नाय जाह्नव्यां न्यषिञ्चद्वीर्यमैश्वरम्। सापि सप्तार्चिषा क्षिप्तं तेजस्तद्वोढुमक्षमा हिमवत्प्रान्तकान्तारे श्रान्ता शरवणे जहौ। तत्राभूत्कृत्तिका प्रीत्यै षोढारूढमुखाम्बुजम् तारकध्वान्तविध्वंसी सद्यः षाण्मातुरं महः। त्रैविध्यं श्रूयतां वत्स सरितस्त्रिदिवौकसां यथोक्तं हव्यमश्नन्त्याः देवताया इवाध्वरे। पुरीम् अयोध्यामध्यास्त सावित्रः सगरो नृप केशिनी सुमतिभ्याञ्च लङ्घितप्रथमाश्रमः। सपुत्रीयन् सपत्नीकः तपस्तेपे समाश्यतम् भृगुः प्रीतमनास्तस्मै ददौ दायादसम्पदम्। असमञ्जं सुतं लेभे वैदर्भी केशिनीतयोः षष्टिं पुत्रसहस्राणां सुमतिश्च यवीयसी। असमञ्जसचारित्रम् असमञ्जम् अपोह्यसः आरब्धहयमेधः सन् अमुञ्चत तुरङ्गमम्। क्रव्यादवपुषा सोऽयम् अहारि हरिणा हयः ततस्तं नष्टमन्वेष्टुं सौमतेयाः प्रतस्थिरे। सर्वे सपर्वताम् उर्वीं खनन्तः सगरात्मजाः चक्रुः जर्झरितध्वान्तं नागलोकं नखांशुभिः। त एते तपसा दीप्ते तमस्तोमप्रमाथिनि कापिले ज्वलने वीरा लेभिरे शलभोपमाम्। असमञ्जसुतं पौत्रम् अंशुमन्तम् अथाब्रवीत् सप्तिं हृत्वा समाधत्तां सप्ततन्तुं भवान् इति।
सोऽपि गत्वा बिलं तत्र दृष्ट्वा भस्मीकृतान् पितॄन् साश्रुस्तेभ्योऽञ्जलिं दित्सुः चरल्लेभे तुरङ्गमम्। मातुलो गरुडस्तेषाम् एनं तत्रैवमब्रवीत् गङ्गाम् इहानय आयुष्मन् येषाम् एषा गतिः परा। ततस्तनयवृत्तान्तं श्रुत्वा लब्धतुरङ्गमः समाप्य सगरः सत्रं पुत्रशोकाद्दिवङ्गतः। अथांशुमान् अयं राज्यं चिराय परिपालयन् दिलीपे न्यस्तभूभारः तपस्तेपे हिमालये। दिलीपेऽपि दिवं याते श्रुत्वा वृत्तं भगीरथः अमर्त्यसरितं कर्तुं मेने मर्त्यतरङ्गिणीम्। ततो गोकर्णमासाद्य तपस्यति भगीरथे देवो देवापगां वोढुम् अन्वमंस्त दयानिधिः। अथ वीची च यच्छन्न दिगन्तगगनान्तरा शशाङ्कशङ्खसम्भिन्न तारामौक्तिकदन्तुरा। तरङ्गाकृष्टमार्तण्ड तुरङ्गायासितारुणा फेनच्छन्न स्वमातङ्ग मार्गणव्यग्रवासवा। आविशाखाशिखोन्नेय नन्दनद्रुमकर्षणा एकोदकनभो मार्ग दिङ्मूढदिवसेश्वरा। आवर्तगर्तसम्भ्रान्त विमानप्लवविप्लवा नीलजीमूतशैवाल कृतरेखा हरित्तटा। अवलेपभराक्रान्ता सुरलोकतरङ्गिणी पपात पार्वतीकान्तजटाकान्तारगह्वरे। अलब्धनिर्गमा शम्भोः कपर्दादमरापगा दधौ दूर्वाशिखालग्न तुषारकणिकोपमाम्। अदृष्ट्वा तां नदीं तत्र तुष्टाव परमेश्वरम् भगीरथो विधेः क्रौर्यात् परीक्षीण मनोरथः। गङ्गा सप्ताकृतिर्जाता न्यपतत् हरमूर्धनि तेन स्तुत्या प्रसन्नेन क्षिप्ता बिन्दुसरस्यपि। तासु प्राचीं गतास्तिस्रः तिस्रः प्राचेतसीं दिशम् अन्या पितृक्रियोद्युक्त भगीरथ पथानुगा। सैषा भागीरथी जह्नोः सत्रक्षेत्रं समावृणोत् तां स पीत्वा ततः शान्तो जहौ श्रोत्रेण वर्त्मना। तया तटिन्या जाह्नव्या प्रापयत्त्रिदिवं पितॄन् भगीरथः पुरं प्राप परिपूर्णमनोरथः। अथ दाशरथिः आकर्णितभागीरथी कथः तां सरितं विलङ्घ्य विशालां विलोक्य पुरीं कस्येयमिति गाधिनन्दनम् अपृच्छत्। सोऽपि एवम् अवोचत् पुरा खलु सुरासुराणां सुधानिमित्तं मिथो विरोधे प्रवृत्ते मायां विश्वमोहिनीं विश्वरूपः प्रदर्श्य दैतेयनिधनं शतधारपाणिना कारयामास। तेषां जननी दितिः अतिवेलमन्युः शतमन्युशासनं कमपि पुत्रं लब्धुकामा पत्युः मारीचस्य वचनात् कुशप्लवे सुचिरं तपश्चचार। तां कैतवेन शुश्रूषमाणः शतधारपाणिः पादकलितकचकलापाम् आपन्ननिद्राम् अपवित्रा इति निर्वर्ण्य अवगाहिततदीयजठरः सप्तधा गर्भं निर्भिद्य निर्जगाम।
दितिरपि विदिततनयवृत्तान्ता तान्यपि खण्डानि आखण्डलेन सप्तमरुतः कारयित्वा त्रिविष्टपं प्रविष्टा अलम्बुषायामिक्ष्वाकोर्जातः कश्चिन्महीपतिः विशालेति स्वनाम्नात्र विशालां विदधे पुरीम्। तदनु तद्वास्तव्येन सुमतिनाम्ना नृपतिना कृतातिथ्यः सराजपुत्रः भगवान् विश्वामित्रः तत्र निशीथिनीं नीत्वा मिथिलां प्रति प्रस्थितः। प्रतपसाम् उत्तमस्य गौतमस्य आश्रमं प्रदर्श्य तद्दारानुसक्तां कथाम् इत्थम् अकथयत्। अत्रागमद्गौतमधर्मदारान् अनार्यजुष्टेन पथा महेन्द्रः सचक्रुधा निर्वृषणं वृषाणं भार्यामदृश्यां च मुनिश्चकार। वनमेतद्गते रामे शापान्मुक्ता भविष्यसि इत्युक्त्वा गौतमः पत्नीं हिमाद्रिं तपसे ययौ। इत्थं विदितवृत्तान्ते देवतानां गणे तदा पितॄणां प्राभवाल्लेभे मेषस्य वृषणं वृषा। तदेनम् एनसो मुक्तां प्रतिगृह्णातु गौतमः इति तस्याश्रमं भेजे साकं रामेण कौशिकः। दुःखे सुखे च रज एव बभूव हेतुः तादृग्विधे महति गौतमधर्मपत्न्याः। यस्माद्गुणेन रजसा विकृतिं गता सा रामस्य पादरजसा प्रकृतिं प्रपेदे। तस्मिन् अहल्यया गौतमेन च कृतमातिथ्यं विश्वामित्रः स राजपुत्रः प्रतिगृह्य मिथिलोपकण्ठभुवि जनकयजनभवनम् अभजत। तदनु जनकेन विधिवदभ्यर्चिते तस्मिन् निमिकुलपुरोधाः शतानन्दः रघुनन्दनम् एवम् अभाषत। तिष्ठन् क्षत्रार्हवृत्तौ मुनिरगमदसौ आश्रमं ब्रह्मसूनोः आतिथ्यं तत्र लब्ध्वा निरवधि सुरभेः प्राभवादित्यवेत्य। सा तेन प्रार्थिताभूत् तदनु मुनिवरेणाभ्युपेते चकर्ष क्रोशन्तीं तां तयैव प्रचुरबलजुषा कान्दिशीको बभूव। बहुशः तद्बलचकितस्य तपोबल अधिकृत विविध आयुध निगमस्य भूयोपि सुरभिनिमित्तं समारब्ध समरस्य दिव्यास्त्रपरम्परां ब्रह्मदण्डेन निरुन्धन् अरुन्धती जानीहि अवतस्थे। ततोऽयं जातव्यलीकः क्षात्रात् तेजसः परं ब्राह्ममेव महोमहीयः इति निश्चित्य तत्सिद्धये दक्षिणस्यां दिशि तीव्रतरं तपश्चचार। अथ सावित्रः क्षत्रियः त्रिशङ्कुः सशरीरः स्वर्गसिद्धिम् अभ्यर्थमानः वसिष्ठेन प्रत्याख्यातः तस्य पुत्रैः महोदयादिभिः निर्बन्धकुपितैः दत्तचण्डालभावः तमेनं शरणम् अभजत। असावपि तन्मनोरथपरिपूर्तये क्रतुमेकं प्राक्रमत। तत्र समागतेषु ब्राह्मणेषु जुगुप्सया त्रिशङ्कोः अनागतान् वसिष्ठपुत्रान् अयं शापेन श्वभक्षकान् अकरोत्। ततः क्रतुभुजां वर्गेऽपि स्वर्गाद् अनवतीर्णे अयं महात्मा तपसः प्रभावात् आरोपयामास दिवं त्रिशङ्कुं नीलाम्बरं निह्नुतराजवेषं वर्षानिशीथात् अविशेषवेषम्। अपातयत् स्वर्गमुपाश्रयन्तं सञ्जातमन्युशतमन्युरेनं ततोऽवलम्ब्यास्य नियोगशङ्कुं लेभे त्रिशङ्कुर्गगने प्रतिष्ठाम्। ततः गीर्वाणगणप्रार्थनया परित्यक्तभुवनान्तरनिर्माणकर्माणं तत्र तपः प्रत्यूहः प्रत्युद्भूतः इति पश्चिमायां दिशि पुष्करे
पुष्कलं तपश्चरन्तम् अमुम् अम्बरीषयज्ञपशुविनाशप्रायश्चित्तार्थं बह्वीभिः गोभिः कृत्वा नरपशुतां नीयमानः तावत् रुचिकस्य मध्यमपुत्रः शुनश्शेपः शरणम् अयाचत। अयं भगवान् निजतनयविनिमयेन रक्षितुम् एनम् उन्मुखः पराङ्मुखेभ्यः तेभ्यः हविष्यन्दादिभ्यः शापेन वसिष्ठपुत्रदशां दत्त्वा गाथाद्वयप्रीताभ्याम् इन्द्रोपेन्द्राभ्याम् अम्बरीषं शुनश्शेपञ्च परिपूर्णमनोरथौ कारयामास। ततः तपस्यन्तम् एनं मेनकासङ्गतः तपोभङ्गश्चिरम् अङ्गीचकार। पश्चात्तापाभिभूतः अयम् उत्तरे भूभृतिकौशिकीतीरे घोरं तपश्चचार। तत्र जम्भारिप्रहितां रम्भां शैलीभव इति शप्त्वा पूर्वस्यां दिशि निरस्तनिश्वासं तपश्चरति अमुष्मिन् ऊषणा तपोग्नेः उद्विग्नित अमरसखः तामरस आसनः सन्निधाय जितेन्द्रियत्वात् ब्रह्मर्षिरसि वसिष्ठोऽपि व्याहरतु भवन्तम् इति अभाषत। असौ वसिष्ठनिर्देशात् ब्रह्मर्षित्वम् अविन्दत यथोपनय संस्कारात् द्विजन्मा ब्रह्मवर्चसम् इति जनकपुरोधश्लाघितो गाधिसूनुः सह नृपतनयाभ्यां शर्वरीं तत्र नीत्वा विधिवददिशदर्घ्यं पुष्पदर्भाग्रगर्भं सरसिजदयिताय ज्योतिषे छान्दसाय। तदनु जनकराजधानीं रामलक्ष्मणनिरीक्षणकौतुकात् अनवरतपतितेन विकचकुवलयनिचय उपचीयमानमेचकमरीचिम लिम्लुचेन पौरनारीलोचनरोचिषा कवचितनरपतिपथां विश्वामित्रः प्रविश्य दाशरथतनयौ इदम् अभाषत। अस्यां खलु नगर्याम् आरब्धयज्ञस्य जनकस्य भागधेयात् सीतानामधेयभाजनम् अजीजनत् कन्यारत्नं रत्नगर्भा भगवती। अस्याः पुनः किमपरं माहात्म्यम्? देव्या यस्या वसनमुदधिः पीठिका हाटकाद्रिः हारः सिन्धुः सगरतनयः स्वर्गमार्गैकबन्धुः क्रीडाशैलः प्रथमपुरुषक्रोडदंष्ट्रा च तस्याः सीता मातुर्जगति मिथिलां सूतिका गेहमाहुः। तत्र सीता विवाहार्थम् अमरैरपि दुष्करम् जनकः कल्पयामास धनुरारोपणं पणम्। ततो महर्षिर्जनकस्य राज्ञः सभां सुधर्मा सदृशीं प्रपेदे तौ चापतुश्चापविलोकलोलौ स चापकौ कोसलराजपुत्रौ। तत्र विधिवदभ्यर्चितः कथित दशरथतनयवृत्तान्तः कौशिकः कौशिकप्रमुखैः अमरैः अस्मत्कुलमहत्तरे देवराते निक्षिप्तं विशेषतः सीताशुल्कार्थं मया रक्षितमिदम् इति जनकेन प्रदर्शितस्य चापस्य आरोपणाय रामम् आदिदेश। रामे बाहुबलं विवृण्वति धनुः यज्ञे गुणारोपणम् मा भूत् केवलमात्मना तिलकिते वंशेऽपि वै कर्तने। आकृष्टं नितरां तदेव न परं सीतामनोऽपि द्रुतं भङ्गस्तस्य न केवलं क्षितिभुजां दोस्तम्भदम्भस्य च। रामाकर्षणभग्नकार्मुकभुवाध्वानेन रोदोरुधा दृप्तक्षत्रयशस्सितच्छदकुले जीमूतनदायितम् वीरश्रीप्रथमप्रवेशसमये पुण्याः घोषायितं सीतायाः किल मानसे परिणये माङ्गल्यतुर्यायितम्। नवः कठिनकर्षणत्रुटितचापजन्माक्षणात्
दिशां द्विरदधीङ्कृतः कृतहरित्पतिः स्वागतः जगद्भ्रमणकौतुकोच्चलितरामकीर्त्यङ्गना प्रयाणपटहध्वनिं प्रथयति स्म तारध्वनिः। तत्र दशरथः सीतापरिणयकृतनिश्चयजनकप्रहितदूताहूतः पुरोहित अभ्युपगमात् मिथिलाम् उपागमत्। यत्कीर्तिस्तिलकायते सुरवधूसङ्गीतगोष्ठीमुखे येनाद्यः पितृमान् पुमान् वसुमती येनैव राजन्वती। इन्द्रः सङ्गरसङ्कटेषु विजहौ वीरस्य यस्योन्मुख प्रेङ्खत् स्यन्दनकेतनाम्बरदशा सन्दर्शनात् दुर्दशाम्। जनकस्वकनीयांसम् आजुहाव कुशध्वजं हत्वा युधिसुधन्वानं साङ्काश्ये स्थापितं पुरे। तदनु ताभ्याम् अभ्यर्चितः सपुरोहितः दशरथः तत्र पुत्राणां गोदानमङ्गलं निर्वर्तयामास। जग्राह जनकात् सीतां ताता देशेन राघवः आम्नाय शासनेनार्चां यजमानादिवानलः। आश्चर्यमेतत् गुणमनिमिषचापे कञ्चिदारोप्य सीतां कुशिकतनयवाक्यात् अग्रहीद्रामभद्रः। तदनु जन्मा मैथिलेन्द्रस्य चित्ते निहितबहुगुणः सन् ऊर्मिलां लक्ष्मणोऽपि। ततो भरतशत्रुघ्नौ कुशध्वजनियोगतः माण्डवीश्रुतकीर्तिभ्याम् अभूतां गृहमेधिनौ। अथ दशरथः तनयैः सह कृतविवाहैः विदेहेभ्यः प्रतिनिवर्तमानः संवर्तसमयसमुजृम्भितहुतवः दुस्सह रोषं भीषणदुर्वारपराक्रमं क्षत्रवर्गगर्वसर्वङ्कष परश्वदधाराधीनरुधिरधाराकल्पितपितृतर्पणं दर्पवताम् अग्रेसरम् उग्रप्रतापिनं तपःसमुचितवल्कलवसनमपि वासनावशात् अनतिपरिमुषितयुद्धश्रद्धं मध्ये मार्गं भार्गवं मुनिं रामम् अद्राक्षीत् अप्राक्षीत् च। तन्निरीक्षणादेव प्रक्षीणहर्षोऽपि महर्षिभिः सह विधाय सपर्याम् आर्यशील कुशलमिति। अथ दशरथवाणीं तामशृण्वन् प्रसन्नां भृगुपतिरिदमूचे प्रश्रितं रामभद्रम् अवजिगमिषुरासं जीर्णचापात्तकीर्तेः अविदितपरशोस्ते दोर्मदं कार्मुकेऽस्मिन्। आदाय तत्सगुणमाशु विधाय तत्र सन्धाय बाणमवधार्य तपोधनत्वं तज्जीवितस्य दयमानमनामनीषी सम्भूतघोरसमरात् विरराम रामः। तावुभौ भृगुवंशसम्भवौ चापदण्डजमदग्निसम्भवौ प्रह्वभावमवलम्ब्य केवलं राघवार्पितगुणौ बभूवतुः। युगपत्प्रापगुणयोः चापभार्गवरामयोः रुजुता वक्रतां प्राप वक्रतापि तथार्जवम्। ततस्तत्क्षणम् अमोघेन राघवः शरेण भार्गवस्य स्वर्गतिं रुरोध। स्थाने हि तत् नूनं जनेन पुरुषे महति प्रयुक्तम् आगः परं तदनुरूपफलं प्रसूते कृत्वा रघुद्वह गतेः क्षणमन्तरायं यद्भार्गवः परगतेर्विहतिं प्रपेदे। अथ संक्रांतया जामदग्निशक्तिसम्पदा सम्पन्नं पन्नगपरिवृढभोगभुजाभिरामं रामम् अविरलम् आलिङ्ग्य मूर्ध्नि उपाघ्राय दशरथः परिखयेव परिसरे परिसरन्त्या सरयूसरितानुविद्धां
ಅಯೋಧ್ಯಾಂ ದಾರಕಾನ್ ಸದಾರಾನ್ ಸಾದರಂ ಅವಲೋಕಯಂತೀನಾಂ ಪೌರಪುರಂಧ್ರೀಣಾಂ ನೀರಂಧ್ರಿತಗವಾಕ್ಷೈಃ ಕಟಾಕ್ಷೈಃ ಸೌಂದರ್ಯವಂಚಿತತಾಪಿಚ್ಛೈಃ ಪಿಂಚಾತಪತ್ರಾಯಮಾಣಧಬಲಾತಪತ್ರಃ ಪ್ರವಿವೇಶ. लज्जावशादविशदस्मरविक्रियाभिः ताभिर्वधूभिरतिवेलमवाप्तसौख्यान् इक्ष्वाकुनाथतनयान् प्रथमोरसानां तारुण्ययोगचतुरः चतुरस्सिषेवे. ವಿದ್ಯಯೇವ ತ್ರಯೀ ದೃಷ್ಟ್ಯಾ ದರ್ಭಪತ್ರಾಗ್ರಧೀಃ ಸುಧೀಃ ರಾಜಪುತ್ರ್ಯಾ ತಯಾ ರಾಮಃ ಪ್ರಪೇದೆ ಪ್ರೀತಿಮುತ್ತಮಾಂ. ಇತಿ ಬಾಲಕಾಂಡಃ ಸಮಾಪ್ತಃ. ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು.